भूर्भुवस्वा श्रीगुरुपादकाभ्यो नमः ध्यायेत् ध्यानं पादयोर्पादं जलाचमनीयम् ॐ एतावानस्यामहिमातो यायांस्यपोरुघः पादो शब्दसवा भूतानि त्रिपा तस्यामृतन्दे भूर्भुवस्वा श्रीगुरुपादकाभ्यो नमः पादयोर्पाद्यं समर्पयामि स्योर्यं त्रिपादोर्ध्वौदे पोरुघः पादो श्रेयः भवतु नः ततो जघ्वन् व्यग्रामशासनानशने अर्घ्यान्ते सर्वाणि स्नापयामि अथ पैस्नानं मां पयाः प्रथिव्या पायो घृधि भूपाय दिव्यान्ताय पायो नापायसवादेः प्रदिशासन्तो मह्यं भूर्भुवस्वा श्रीगुरुपादुकाभ्यो नमः पैस्नानीयं समर्पयामि पैस्नानान्ते पुनः शुद्धोदकस्नानीयम् अथ दधिस्नानम् ॐ दधितरावणौ अघारिघञ्जिषणं दहि हीनासुरभिनौ मुखा कारत्रणाय गुंखेताय तदा भूर्भुवस्वा श्रीगुरुपादुकाभ्यो नमः दधिस्नापयामि दधिस्नानान्ते पुनर्शुद्धोदकस्नानीयं समर्पयामि शुद्धोदकस्नानान्ते अथ घृतस्नानीयम् ॐ घृतां निर्घृत घृतामस्याजो निर्घृत घृतो घृतं वस्य धामाः आनुभुवामादाय प्रसवाः घृतं वृथावाक्षिहव्यं भूर्भुवस्वा श्रीगुरुपादुकाभ्यो नमः घृतस्नानीयं समर्पयामि घृतस्नानान्ते पुनर्शुद्धोदकस्नानीयम् अथ मधुस्नानीयम् ॐ मधुपातारिताय ते मधुक्षरन्ति हिन्दवः माद्भिर्नाः सन्तोषधीः मधुनक्कमुतौ खसौ मधुमत्तार्धिवक्वं रजाः मधुद्यौ रस्तुनाः पिता मधुपान्नौ अस्तु गावो भवन्तु नः भूर्भुवस्वा श्रीगुरुपादुकाभ्यो नमः मधुस्नानीयं समर्पयामि मधुस्नानान्ते पुनर्शुद्धोदकस्नानीयम् अथ शर्करा स्नानीयम् ॐ अपागुमराधामदवायाधत्वं ऊर्जै सन्तत्वं समाहितम् अपागुमरसस्तज गृह्णामुत्तमुपायमग्रहीत्वा शीघ्रायित्वा दुष्टं गृह्णामेघत् योनिन्द्रायित्वा दुष्टतमः भूर्भुवस्वा श्रीगुरुपादुकाभ्यो नमः शर्करास्नानीयं समर्पयामि शर्करास्नानान्ते पुनर्शुद्धोदकस्नानीयम् अथ पञ्चामृतस्नानम् ॐ पञ्चामृत्याः सरस्वतीमभियान्ति ससरोदसाः सरस्वती तु पञ्चधासो देशे भवत्सरिता भूर्भुवस्वाः श्रीगुरुपादुकाभ्यो नमः पञ्चामृतस्नानीयं समर्पयामि पञ्चामृतस्नानान्ते पुनः शुद्धोदकस्नापयामि ॐ शुद्धबालाः सर्वशुद्धबालो मणिवादत्ताश्विनाः श्वेताः श्वेतांशो रुणस्ते रुद्राय पशुपदाय कर्णायाम अभरिक्तारो ध्यानभोरूपाः कार्जन्याः भूर्भुवस्वा श्रीगुरुपादुकाभ्यो नमः पुनर्शुद्धोदकस्नानान्ते गन्धोदकस्नानम् ॐ त्वं गन्धर्वाघन स्वामिन्द्र
पुत्रस्त्वां प्रियतपते त्वामोखादे सोमो राजा विद्वान् क्षमादामुच्यता भूर्भुवस्वाहा श्रीगुरुपादुकाभ्यो नमः गन्धोदकस्नापयामि पुनर्शुद्धोदकस्नानीयं समर्पयामि शुद्धोदकस्नानान्ते पुत्रे निर्मालविसर्जेत दूसरे पास और ये पुष्प रखे